दिक्पालानां युधाः पूर्वासायां समुत्तुङ्गशृङ्गापूरमरावती नानोपवनसंयुक्ता महेन्द्रस्तत्र राजते स्वर्गशोभाचया स्वर्गे यावती स्यात्ततोऽधिका समिष्टिशतनेत्रस्य सहस्रगुणतः स्मृता ऐरावतसमारूढो वज्रहस्तः प्रतापवान् देवसेना परिवृतो त्रशतक्रतुः देवाङ्गना गणयुता शची तत्र विराजते

पुरोगमैः निजशक्तियुतो भास्वत्तनयोऽस्ति यमो महान् नैऋत्यां दिशि राक्षस्यां राक्षसपरिवारितः खड्गदारी स्फुरन्नस्ते निरितिर्निजशक्तियुको वारुण्यां वरुणो राजा पाशधारा प्रतापवान् महाझुषसमारूढो वारुणि मदविह्लः द्विजशक्तिसवायुस्को विजयादौ गणान्वितः समास्ते वारुणे लोके वरुणा निरताकुलः वायुकोणे वाय। वायुलोको वाय। वायुस्तत्राधितिष्ठति वायुसाधनसंसिद्धा योगिभिः परिवारितः द्वि ध्वजहस्तौ मृगवाहनसंस्थितः परिवृतो निजशक्तिसमन्वितः उत्तरास्यं दिशि महान्यक्षलोकोऽस्ति भूमिप यक्षाधिराजस्तत्रास्ते वृद्धिवृद्ध्याधिशक्तिभिः धननायकः मणिभद्रः पूर्णभद्रो मणिमान्मणिकन्दरः मणिभूषो मणिस्रद्विमणिकार्मुकधारकः इत्यादि यक्षसेनानि सहितो निजशक्तिको ईशान्यकोणे संप्रोक्तो रुद्रलोको महत्तरः अनर्घ्यरत्नखचितो यत्र रुद्रोधिधैवतं मन्युमान् दीप्तनयनो बद्धपृष्ठमहे स्फूर्यधनुर्वामहस्तोदिज्यधन्वभिरावृतः स्वसमानैरसङ्ख्यातरुद्रै सूरवरायुधैः विकृतास्यैः कराडा कराडास्यैर्वमद्वह्निभिरास्यतः दशहस्तै शतकरैः सहस्रभुजसंयुतैः दश पादैर्दशग्रीवै श्रिनेत्रैरुग्रमूर्तिभिः अन्तरि आंतरिक, अन्तरिक्षचरा ये चा ये च भूमिश्चरा स्मृताः रुद्राध्याये रुद्रास्यै रुद्रास्यैश्वरैश्च समावृतः रुद्राणि कोटिसहितो भद्रकाल्यादिमातृभिः नानाशक्तिसमाविष्टढामर्यादिगुणावृतः वीरभद्रादिसहितो रुद्रो विराजते मुण्डमालाधरो नागवलयो नागकन्धरः व्याघ्रचर्मपरिधानो गजचर्मोत्तरीयकः चिताभस्माङ्गलिप्ताङ्गः प्रमदादिगणावृतः निनदड्ढमरुद्वानैर्बधिरीकृतदिग्मुखः अट्टहासा स्फोटशब्दैः सन्तासित सन्त्रासिन सन्त्रा भूतसङ्घसमाविष्टो भूतावासो महेश्वरः ईशान दिक्पतिः सोऽयं नाम्ना चेशान एव च इति श्रीदेवी भागवते महापुराणे अष्टादश